अथ कठोपनिषत् अथ षष्टिवल्ली ऊर्ध्वमूलो अवाक्शाख एषोऽश्वत्थसनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिल्लोकाश्रिताः सर्वे तदुनात्येति कश्चन एतद्वै तत् यदिदं किञ्च जगत्सर्वं प्राणये निःश्रितं महद्भयं वज्रमुद्यतं य एतद्विदुरमृतास्ते भवन्ति भयादस्याग्निस्तपति भयात्तपति सूर्यः भयादिन्द्रश्च वायुश्च मृत्युर्धावति पञ्चमः इह चेदशकद्बोद्धुं प्राक्शरीरस्य विस्रसः ततः सर्गेषु लोकेषु शरीरस्त्वाय कल्पते यथादर्शे तथात्मनि यथा स्वप्ने तथा पितृलोके यथाप्सु परिवददृशे तथा गन्धर्वलोके छायातपयोरिव ब्रह्मलोके इन्द्रियाणां पृथग्भावम् उदयास्तमयो च यत् पृथगुत्पद्यमानानां मत्वा धीरो न शोचति इन्द्रियेभ्यः परं मनो मनसः सत्त्वमुत्तमम् सत्त्वादधिमहानात्मा महतो व्यक्तमुत्तमम् अव्यक्तात्तपरः पुरुषो व्यापको लिङ्ग एव च यं ज्ञात्वामुच्यते जन्तुरमृतत्वं च गच्छति न सदृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैननं हृदा मनीषा मनसा विक्लुप्तो य एतद्विदुरमृतास्ते भवन्ति यदा पञ्चावतिष्ठन्ते ज्ञानानि मनसा सह बुद्धिश्च न विचेष्टत तामाहुः परमां गतिम् तां योगमिति मन्यन्ते स्थिरामिन्द्रियधारणाम् अप्रमत्तस्तदा भवति योगो हि प्रभवाप्ययौ नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा अस्तीति प्रभृतोऽन्यत्र कथं तदुपलभ्यते अस्तीत्येवोपलब्धस्तत्तभावेन चोभयोः अस्तीत्येवोपलभ्यस्य तत्त्वभावः प्रसीदति यदा सर्वे प्रमुच्यन्ते कामा यस्य हृदि श्रिताः अथमर्त्योऽमृतो भवन्यत्र ब्रह्म समश्नुते यदा सर्वे प्रविद्यन्ते हृदयस्येह ग्रन्थयः अथमर्त्योऽमृतो भवत्ये तावदनुशासनम् शतं चैका च हृदयस्य नाङ्गस्तासां मूर्धनभिनः श्रुतैका तयोर्धमानमृतत्वमेति विङ्गङ्गया उक्क्रमणे भवन्ति अङ्गुष्ठमात्रपुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाच्शरीरः प्रवृहेन्मृग अधिवेशिकाधैर्येण तं विद्याच्चक्रमृतत्वं तं विद्याच्चक्रमृतमृतत्वमिति
मृत्युप्रोक्तां नचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृष्णं ब्रह्मा प्राप्तो विरजो बुद्धिमृत्यु यथोऽप्येवं यो विद्यतां त्वमेव। इति षष्ठी वल्ली समाप्ता च कठोपनिषत्।